तनुः कार्यः कार्योऽस्मिन् अस्मिन्नेव एव लोके लोकर्धादि अर्धात्यादित्यः आदित्यो भवति भवतीयम् इयं वै वा अदितिः अदितिरस्याम् अस्यामेव एव प्रतितिष्ठति तिष्ठत्यथो अथो अस्याम् अथो इत्यथो अस्यामेव एवाधि अधियज्ञम् यज्ञम् तनुते तनुते यः यो वै संवत्सरम् संवत्सरमुख्यम् संवत्सरमिति संवत्सरम् मुख्यमभृत्वा अभृत्वाग्निम् अग्निम् चिनुते चिनुते यथा यथा सामी सामी गर्भो भवद्यते अवपद्यते तादृक् अवपद्यत इत्यवपद्यते तादृगेव एव तदार्तिम् आर्तिमा अर्चेद्वैश्वानरम् वैश्वानरम् द्वादशकपालम् पुरस्तात् द्वादशकपालमिति द्वादशकपालम् पुरस्तान्निः निर्वपेत् संवत्सरः संवत्सरो वै संवत्सर इति संवत्सरः वा अग्निः अग्निर्वैश्वानरः वैश्वानरो यथा संवत्सरम् संवत्सरमाप्त्वा संवत्सरमिति संवत्सरम् आप्त्वा काले काल आगते विजायते आगत इत्यागते विजायत एवम् विजायत इति विजायते एवमेव एव संवत्सरम् संवत्सरमाप्त्वा संवत्सरमिति संवत्सरम् आप्त्वा काले काल आगते आगतेऽग्निम् आगत इत्यागते अग्निम् चिनुते चिनुतेन नार्तिम् आर्तिमा आर्च्छति अर्च्छत्येषा एषा वै वा अग्नेः प्रिया प्रिया तनोः तनोर्यत् यद्वैश्वानरः वैश्वानरः प्रियामेव एवास्य अस्य तनुभमव अवरुन्धे रुन्धे त्रीण्येतानि एतानि हवीगूषि भवन्ति त्रय इमे लोकाः येषाम् लोकानाम् रोहायेति रोहाय प्रजापतिः प्रजापतिरिति प्रजापतिः प्रजा सृष्ट्वा प्रजा इति प्रजाः सृष्ट्वा प्रेणानो अनुप्राणयति
अविशत् अविशत्ताभ्यः ताभ्यः पुनः पुनः सम्भवितुम् सम्भवितुम् सम्भवितुमिति सम्भवितुम् नाशक्नोत् अशक्नोत् सः सोऽब्रवीत् अब्रवीदुद्धवत् नर्धवदित् इत्सः स यः यो मेतः इतः पुनः पुनः सञ्चिनवत् सञ्चिनवदिति सञ्चिनवदिति सञ्चिनवतु इति तम् तन्देवाः देवाः समचिन्वन् अचिन्वन्ततः ततो वै ते तार्थुवन् आर्थुवन् यत् समचिन्वन् समचिन्वन्तत् समचिन्वन्निति अचिन्वन् तच्चित्यस्य चित्यस्य चित्यत्वम् चित्यत्वय्यः चित्यत्वमिति चित्यत्वम् य एवम् विद्वानग्निम् अग्निम् चिनुते चिनुत अध्वादि अध्वाद्येव एव कस्मैकम् कमग्निः अग्निश्चीयते चीयते इत्याहुः आहुरग्निवान् अग्निवानसानि अग्निवानित्यग्निवान् असानीति इति वै वा अग्निः अग्निश्चीयते चीयते अग्निवान् अग्निवानेव अग्निवानित्यग्निवान् एव भवति कस्मैकम् त्वमग्निः अग्निश्चीयते चीयत इति इत्याहुः आहुर्देवाः देवा वा वेदन्नो वेदन्निति इति वै वा अग्निः अग्निश्चीयते चीयते विदुः विदुरेणम् एवम् देवाः कस्मैकम् कमग्निः अग्निश्चीयते चीयत इति इत्याहुः आहुर्गृह्यसानि असानीति इति वै वा अग्निः अग्निश्चीयते चीयते गृह्येव एव भवति कस्मैकम् कमग्निः अग्निश्चीयते चीयत इति इत्याहुः आहुः पशुमानिति पशुमान् असानीति इति वै वा अग्निः अग्निश्चीयते चीयते पशुमानेव पशुमानिति पशुमान् एव भवति कस्मैकम् कमग्निः अग्निश्चीयते चीयत इति इत्याहुः आहुः सप्तमा मा पुरुषाः पुरुषा उपजीवान् जीवानिति इति वै वा अग्निः अग्निश्चीयते चीयते त्रयः प्राञ्जस्त्रयः त्रयः प्रत्यञ्ज आत्मा सप्तम एतावन्त एव
एवैनम् एनममुष्मिन्नो अमुष्मिन् लोके लोक उपजीवन्ति जीवन्ति प्रजापतिः प्रजापतिरग्निम् प्रजापतिरिति प्रजापतिः अग्निमचिकीषत अचिकीषत तम् पृथिवी अब्रवीन्न न मयि वैरग्निम् अग्निम् चेष्यसेति अतिमा धक्ष्यति सा त्वातिदह्यमाना अतिदह्यमानावि अतिदह्यमानेत्यति दह्यमाना धविष्ये सः स पापीयान् भविष्यसीति इति सः सोऽब्रवीत् अब्रवीत् तथा वै वा अहम् करिष्यामि यथा त्वा नातिधक्ष्यति अधिधक्ष्यतीत्यधिधक्ष्यति इति सः स अमृषत् प्रजापतिः प्रजापतिस्त्वा प्रजापतिरिति प्रजापतिः त्वा साधयतु तया अंगिरस्वध्रुवा सीदेति इमामेव इष्टकान् कृत्वोपाधत्ता अनतिदाहायेत्यनतिदाहाय अग्निम् छिन्वेत तदभिमृषेत् प्रजापतिस्त्वा प्रजापतिरिति प्रजापतिः वा साधयतु तया अंगिरस्वध्रुवा सीदेति इमामेव इष्टकान् उपधत्ते अनतिदाहाय प्रजापतिः अनतिदाहायेत्यनतिदाहाय प्रजापतिरकामयत प्रजापतिरिति प्रजापतिः अकामयत प्रजायेयेति इति सः स मुख्यमवश्यत्तम् तगो संवत्सरमिति संवत्सरम् अभिभस्ततः ततो वै सः प्राजायत अजायत तस्मात् संवत्सरम् भार्यः संवत्सरमिति संवत्सरम् भार्यः प्रैव एव जायते तम् वसवो अब्रुवन् त्वमजनिष्ठा वयम् प्रजायामहे
जायामः इति तं वसुभ्यः वसुभ्य इति वसुभ्यः प्रायच्छत् अयच्छत्तं त्रीण्यहानि अहान्यभिभरुः अभिभरुस्तेन त्रीणि च शतान्यसृजन्त असृजन्त त्रयस्त्रिगोशतम् च त्रयस्त्रिगोशतमिति त्रयः त्रिगोशतम् च तस्मात् त्रयहम् भार्यः त्रयहमिति अहम् भार्यः प्रैव एव जायते तान् रुद्रा अब्रुवन् यूयमजनिध्वम् वयम् प्रजायामहे जायामः इति तं ततो रुद्रेभ्यः प्रायच्छन् अयच्छन्तम् षडहानि अहान्यभिभरुः अभिभरुस्तेन त्रीणि च शतान्यसृजन्त असृजन्त त्रयस्त्रिगोशतम् च त्रयस्त्रिगोशतमिति त्रयः त्रिगोशतम् च तस्मात् षडहम् भार्यः षडहमिति षड् अहम् भार्यः प्रैव एव जायते तानादित्याः आदित्या अब्रुवन् यूयमजनिध्वम् वयम् प्रजायामहे जायामः इति तं तमादित्येभ्यः प्रायच्छन् अयच्छन्तम् तं द्वादशाहानि अहान्यभिभरुः अभिभरुस्तेन त्रीणि च शतान्यसृजन्त असृजन्त त्रयस्त्रिगोशतम् च त्रयस्त्रिगोशतमिति त्रयः त्रिगोशतम् च तस्मात् द्वादशाहम् भार्यः द्वादशाहमिति अहम् भार्यः प्रैव एव जायते तेन वै ते सहस्रमसृजन्तोखागो सहस्रतमीयः सहस्रतमीमिति सहस्रतमीम् य एव मुख्यगो साहस्रम् वेद प्रसहस्रम् पशूनाप्नोति आप्नोतीत्याप्नोति यजुषा वै वा एषा क्रियते यजुषा पच्यते यजुषा विमुच्यते यदुखा सा वै वा एषा एषैतरिहि यातयाम्नि सा यातयाम्नीति यातयाम्नि सा न
पुनः प्रयुज्य प्रयुज्येति प्रयुज्येति प्रायुज्य इत्याहो आहुरग्ने अग्ने युक्ष्वा युक्ष्वा हि ये तव तव युक्ष्वा युक्ष्वा हि देवहोतमान् देवहोतमागो इति देवहोतमानिति देवहोतमान् इत्युखायाम् उखायान् जुहोति जुहोति तेन तेनैव एवैनाम् एनाम् पुनः पुनः प्रयुङ्क्ते युङ्क्ते तेन तेन यातयाम्नि अयातयाम्नि यः अयातयाम्नीत्ययातयाम्नि यो वै वा अग्निम् अग्नियोगे योग आगते आगते युनक्ति आगत इत्यागते युनक्ति युङ्क्ते युङ्क्ते युञ्जानेषु युञ्जानेष्वग्ने अग्ने युक्ष्वा युक्ष्वा हि ये तव तव युक्ष्वा युक्ष्वा हि देवहोतमान् देवहोतमागो इति देवहोतमानिति देवहोतमान् इत्याह आहैषः एष वै वा अग्नेः अग्नेर्योगः योगस्तेन तेनैव एवैनम् एनं युनक्ति युनक्ति युङ्क्ते युङ्क्ते युञ्जानेषु युञ्जानेषु ब्रह्मवादिनः ब्रह्मवादिनो वदन्ति ब्रह्मवादिनः इति ब्रह्मवादिनः वदन्ति यङ्गो यङ्गग्निः अग्निश्चेदव्या चेदव्या उत्ताना इति उत्ताना इत्युत्ताना इति वयसाम् वयसाम् मयि वा एषः एष प्रतिमया प्रतिमया चीयते प्रतिमयेति प्रतिमया चीयते यत् यदग्निः अग्निर्यत् यञ्जम् यञ्जम् जिनुयात् पृष्ठितः पृष्ठित एनमाहुतयः आहुतयाच्छेयुः आहुतय इत्याहुतयः अच्छेयुर्यत् यदुत्थानम् उत्थानन्न उत्थानमित्युदुत्थानम् न पतितुम् शक्नुयात् शक्नुयादसुवर्ग्यः असुवर्ग्योऽस्य असुवर्ग इत्यसुवर्ग्यः अस्य स्यात् प्राचीनम् प्राचीनमुत्थानम् उत्थानम् पुरुषशीर्षम् उत्थानमित्युदुत्थानम् पुरुषशीर्षमुपा पुरुषशीर्षमिति पुरुषशीर्षम् उपदधाति तथाति मुखतः मुखत एवैनम् एनमाहुतयः आहुतयर्च्छन्ति आहुतय इत्याहुतयः अर्च्छन्ति नोत्थानम् उत्थानम् चिनुते उत्थानमित्युदुत्थानम् चिनुते सुवर्ग्यः सुवर्ग्योऽस्य सुवर्ग इति सुवर्ग्यः अस्य भवति भवति शौर्या शौर्या जुहोति जुहोति चक्षुः चक्षुरेव एवास्मिन् अस्मिन् प्रति प्रतिदधाति
द्विः द्विर्जुहोति जुहोति द्वे द्वे हि द्वे इति द्वे हि चक्षुषी चक्षुषी समान्या चक्षुषी इति चक्षुषी समान्या जुहोति जुहोति समानम् समानगूहि हि चक्षुः चक्षुः समृद्धि समृद्धि देवासुराः समृद्ध्या इति समृद्धि देवासुराः संयत्ताः देवासुरा इति देवासुराः संयत्ता आसन् संयत्ता इति संयत्ताः आसन्ते ते भामम् भामम् वसु वसु सन्नि न्यदधत तद्देवाः देवा वामभृता वामभृता वृञ्जत वामभृतेति वामभृता अवृञ्जत यद्वामभृतः वामभृतो वामभृत्वम् वामभृत इति वामभृतः वामभृत्वम् वामभृत्वमिति वामभृतोत्वम् यद्वामभृतम् वामभृतमुपदधाति वामभृतमिति वामभृतम् उपदधाति भामम् उपदधातीत्युपदधाति वाममेव एव तया तया वसु वसु यजमानः यजमानो भ्रातृव्यस्य वृन्ते वृन्ते हिरण्यमूर्ध्नि हिरण्यमूर्ध्नि भवति हिरण्यमूर्ध्नि हिरण्यमूर्ध्नि भवति ज्योतिः ज्योतिर्वै वै हिरण्यम् हिरण्यम् ज्योतिः ज्योतिर्भामम् वामम् ज्योतिषा ज्योतिषैव एवास्य अस्य ज्योतिः ज्योतिर्भामम् वामम् वृङ्गे वृङ्गे द्वियजुः द्वियजुर्भवति द्वियजुरिति द्वियजुः भवति प्रतिष्ठित्यै प्रतिष्ठित्या इति प्रतिष्ठित्यै आपो वरुणस्य वरुणस्य पत्नयः पत्नय आसन् आसन्ताः ता अग्निः अग्निरभि अभ्यध्यायत् अध्यायत्ताः ताः समभवत् अभवत्तस्य तस्य रेतः रेतः परावदत् अवधत्तत् तदियम् इयमभवत् अभवद्यत् यद्वितीयम् द्वितीयम् परापदत् परापधत्तत् परापददिति परापदत् तदसौ असावभवत् अभवदियम् इयम् वै विराड् विराडसौ विराडिति विराड् असौ स्वराड् स्वराड्यत् स्वराडिति स्वराड् यद्विराजो विराजावुपदधाति विराजाविति विराजो उपदधाति मे उपदधातीत्युपदधाति इमे एव इमे इति मे उपधत्ते धत्ते यद्वै वासौ असौ रेतः रेतः सिञ्चति तत् अस्याम् प्रतिष्ठति तिष्ठति तत् प्रजायते जायते ताः ता ओषधयः ओषधयो वीरुधः वीरुधो भवन्ति याः ता अग्निः अग्निरत्ति अत्ति यः य एवम् वेद
अन्नादो भवति अन्नाद इत्यन्ना अदः भवति यः यो नेतस्वी स्यात् प्रथमायाम् तस्य चित्यामुभे उभे इत्युभे उपदध्यादिमे इमे इतीमे अस्मै समीचीरेतः समीची इति समीची रेतः सिञ्जतः सिञ्जतो यः सिक्तरेताः स्यात् सिक्तरेता इति सिक्ता रेताः स्यात् प्रथमायाम् तस्य उत्तमायामित्युदोत्तमायाम् अन्यागोरेतः रेत एवास्य अस्य सिक्तमुभयतः परिगृह्णाति संवत्सरमिति संवत्सरम् नगम् कञ्चन प्रत्यवरोहेदिति प्रति अवरोहेत् न हि इमे इतीमे कञ्चन प्रत्यवरोहतस्तत् प्रत्यवरोहत इति प्रति अवरोहतः तदेनयोर्भगम् भगन्यः यो वै वा अपशीरुषाणमग्निम् अपशीरुषाणमित्युपशीरुषाणम् अग्निम् चिनुते अपशीरुषामुष्मिन्नो अपशीरुषेत्युपशीरुषा अमुष्मिल्लोके भवति यः यस्य शीरुषाणम् चिनुते सशीरुषाणमिति सा शीरुषाणम् चिनुते सशीरुषामुष्मिन्नो सशीरुषेति सा शीरुषा अमुष्मिल्लोके भवति चित्तिम् जुहोमि मनसा घृतेन यथा देवा आगमनु भीतिहोत्राः आगमन्नित्यागमन्नो भीतिहोत्रावृधः भीतिहोत्रा इति भीतिहोत्राः ऋतावृधः समुद्रस्य ऋतावृध इत्युतावृधः समुद्रस्य भयुनस्य पद्मम् जुहोमि विश्वकर्मणे विश्वकर्मण इति विश्वकर्मणे विश्वाः अहर्त्यगो हविरिति इति स्वयमादृण्णामुपधाय स्वयमादृण्णामिति स्वयम् आदृण्णाम् उपधाय जुहोति उपधायेत्युपाधाय जुहोत्येतत् एतद्वै वा अग्नेः शिरः सशीरुषाणमेव सशीरुषाणमिति सा शीरुषाणम्
चिनुते सुशीरुषा सशीरुषामुष्मिन् सशीरुषेति सा शीरुषा अमुष्मिन् लोके लोके भवति भवति यः य एवं वेद वेद सुवर्गाय सुवर्गाय वै सुवर्गायेति सुवर्गाय वा एष लोकाय लोकाय क्षीयते क्षीयते यत् यदग्निः अग्निस्तस्य तस्य यत् यद यथा पूर्वम् अयथा पूर्वम् क्रियते अयथा पूर्वमित्ययथा पूर्वम् क्रियते सुवर्ग्यम् असुवर्ग्यमस्य असुवर्ग्यमित्यसुवर्ग्यम् अस्य तत् तत्सुवर्ग्यः सुवर्ग्योऽग्निः सुवर्ग्य इति सुवर्ग्यः अग्निश्चितिम् चितिमुपधाय उपधायेत्युपाधाय अभिमृषेत् मृषेच्चित्तिम् चित्तिमचित्तिम् अचित्तिम् छिनवद्वी विद्वान् पृष्ठेव इव भीता वृजिना च मर्तान् राये च न स्वपत्याय देव स्वपत्यायेति अपत्याय देवदितिम् दितिम् च रास्वादितिम् अदितिमुरुष्य उरुष्येति इति यथा पूर्वमेव यथा पूर्वमिति यथा पूर्वम् उपधत्ते धत्ते प्राञ्चलेनम् एनम् चिनुते सुवर्ग्यः सुवर्ग्योऽस्य सुवर्ग्य इति सुवर्ग्यः अस्य भवति भवतीति भवति श्रियकान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् हरिः ओम्। No.